नमः शिवाभ्यां नवयौवनाभ्यं परस्परश्लिष्टावपुर्दराभ्यां नागेन्द्रकन्या नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभिष्टवरप् प्रदाभ्यां नारायणे नार्जितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यं विरिञ्चिविष्ट्व्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यं नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमो शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदाम्बुजाभ्याम् अशेषलोकैकहितं कराभ्यां अशे नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्दराभ्यां कैलासशैलास्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यांशुपापहाभ्यमशेषलोकैकविशेषिताभ्याम् आकुण्ठिताभ्यां स्मृतिसंवृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रतवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशङ्काभमुकाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां जटिलन्दराभ्यां जरामृतिभ्यां च विवर्जिताभ्याम् जनार्धनाब्तोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वाच्छधमल्लिकधमावृद्याम् शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जयत्रयीरक्षणबद्धहृद्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम् स्तोत्रं त्रिसंज्ञं शिवपार्वतीभ्यं भक्त्या पटेद्वादशकं नरो यः सा सर्वसौभाग्यफलानि भुङ्क्ते शतायुरां ते शिवलोकमेते इति श्री उमामहेश्वरस्तोत्रं सम्पूर्णम्